व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशविप्लावयन्माम् आविर्भूयाद्दनकमहिमा मानसेवागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। मान्याः साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य प्रथमपादस्य विचारः प्रचलति। अद्य तस्माच्छसो नः पुंसि अमिपूर्वः सम्प्रसारणाच्च इति सूत्रविषये विचारः अत्र वर्तते। तत्र पूर्वं तस्माच्छसो नः पुंसि इति सूत्रे काशिका ग्रन्थे कीदृशः विचारः आगतः तद्विषये उच्यते। अत्र काशिकाकारः कथयति तस्मात् इत्यस्य अर्थः भवति पूर्वसवर्णदीर्घात्। यतो हि तस्मात् इति पंचमी, अतः तस्मात् इत्यत्रस्य इति सूत्रात् अत्र उत्तरस्य इति उपलभ्यते, तस्यैव अर्थः भवति परस्य इति। तो अत्र तस्मात् इति पदेन कस्य ग्रहणं स्यात्? तेन पूर्वसवर्णदीर्घस्य ग्रहणं भवति। फलतः पूर्वसवर्णदीर्घात् उत्तरस्य शशः अवयवस्य सकारस्य स्थाने पुल्लिङ्गे नकारादेशः भवति। तथैव उक्तमत्र सिद्धान्तकौमुद्यां यत् पूर्वसवर्णदीर्घात् परः यः शशः तस्य नः भवति इत्येव रूपेण कल्पितं। प्रयोगः अत्र वर्तते वृक्षान् अग्नीन् वायून् कर्तॄन् हर्तीन् षण्ढकान् षण्ढकान् स्थूरकान् अररकान् पश्य। सर्वे एते पुल्लिङ्गविशिष्टं स्वार्थं प्रतिपादयन्ति। अर्थात वृक्षान् इति अक इत्यत्र अकारम् आदाय, अग्नि इत्यत्र इकारम् आदाय, वायु इत्यत्र उकारं, कर्तृहर्त इत्यत्र ऋकारं, षण्ढक शब्दः यत् नपुंसकलिङ्गस्य बोधकः तथा पुल्लिङ्गः वर्तते। एवं स्थूरका अररका इति शब्दः अत्र स्त्रीं बोधयति किन्तु पुल्लिङ्गः वर्तते। तो एते सर्वे शब्दाः एवं भूताः पुल्लिङ्गाः सन्तः अत्र विशिष्टं स्वार्थं प्रतिपादयन्ति। अत्र पुल्लिङ्गत्वात् एतेषु सर्वेषु अत्र शशः सकारस्य पूर्वसवर्णदीर्घात् परः शशः सकारस्य नकारः भवति। एवमेव इह तु चञ्चैव चञ्चा, अत्र चञ्चा इति शब्दः। तस्मात् अत्र किं भवति? तो अत्र चञ्चैव चञ्चा अत्र इवे प्रतिकृतौ इति विषये अत्र इवि प्रतिकृतौ इति सूत्रेण अत्र कन् प्रत्ययः भवति। लुम् मनुष्ये इत्यनेन तस्य कनः लुप् भवति। अनन्तरं लुप् युक्तिवद् व्यक्तिवचने सूत्रे अत्र यद्यपि पुल्लिङ्गत्वम् अस्ति तथापि अत्र स्त्रीत्वम् अतिदिश्यते। तेन अत्र शशः सकारस्य नकारस्य पुरुषस्य सवर्णदीर्घात् परोपि तस्य नकारः न भवति। तेन चञ्चाः पश्य बद्रिकाः पश्य इत्येव रूपं भवति। इत्थम् एतत् सूत्रस्य व्याख्यानम् अत्र वर्तते। अत्र एकः प्रश्नः उदेति, तस्मात् अत्र यत् उक्तं तस्माच्छसो नः पुंसि तस्मात् इति कथनं वर्तते, तस्य प्रयोजनं किम् इति तत्र उक्तं। तदा उच्यते चेत् अत्र पूर्वसवर्णदीर्घात् परः यः शशः सकारः तस्य न भवति इति नोच्यते। तर्हि एतांश्चरतः गाः पश्य इत्यापि स्यात्। एतांश्चरतो गाः, अत्र मुख्यम् उदाहरणं गाः इति वर्तते। अत्र गोघटकस्य अत्र उकारस्थाने आत्मं भवति। अथ च अत्र सवर्णदीर्घः कृते सहि गास् इति भवति। अत्र पूर्वसवर्णदीर्घात् परः शशः सकारः नास्ति, दीर्घात् परः केवलं वर्तते। अतः पूर्वसवर्णदीर्घात् इति नोच्यते।
तर्हि गा सकारस्यापि नत्वं स्यात् तन्न भवेत् इति कृत्वा अत्र पूर्वश्रवणे दीर्घात् परः यः शसः तस्य न भवति इत्यर्थः कृतः। एवं तस्मात् छसो नः पुंस्त्यात् शसः इति कथं कथितं वर्तते, तस्मात् सः न इति कथनीयं स्यात्। पूर्वश्रवणे दीर्घात् परः यः सः तस्य न भवति, तदा इत्थम् अर्थः स्यात् तर्हि जसः सकारस्यापि नत्वं स्यात्। वृक्षाः वृक्षा इति तन्न भवेत् इति कृत्वा अत्र शशः इत्यस्य कथनम् अत्र वर्तते। एवं पुंस् इति कथनस्य कः आशयः, तो यह शब्द स्त्रीत्वं स्त्रियां वर्तते, यथा धेनुः बह्वीः कुमारी, अत्रापि शसः सकारस्य नकारः न स्यात्। एतदर्थमत्र पुंस् इत्युक्तं। तो इत्थं व्याख्यानमत्र एतस्य सूत्रस्य काशिका ग्रन्थे विहितं वर्तते। अधुना वयं पश्यामः भाष्यग्रन्थं। भाष्ये तावत् कीदृशः विचारः। भाष्यकारः अत्र अतीव शोभनं विचारं प्रस्तौति एतस्य सूत्रस्य। सः प्रथमम् एवं तत्र जिज्ञासते किमिदं नत्वं पुंसां बहुत्वे भवति आहुषित पुंस शब्दात् बहुषु, अर्थात यदा पुंस शब्दः बहुत्वार्थे विद्यमानः स्यात् तदा स्यात्, अथवा अत्र बहुषु अर्थेषु विद्यमानत्वात् पुंस शब्दात् भवति। किं तात्पर्यम्? एतस्य प्रश्नस्य आशयम् अत्र कैयटः प्रस्तौति। अर्थात पुंस यद् विशेषणं वर्तते तद् विशेषणं कस्य वर्तते? किं शसः विशेषणं? पुं बहुत्वे यः शस् उत्पन्नः तत्सकारस्य नकारः भवति इति अर्थः स्यात्। अथवा प्रकृतेः, अत्र प्रकृतिः कः भवति? अत्र प्रकृतिशब्देन अत्र प्रत्ययस्य ग्रहणं भवति। अथ प्रकृतेः पुंशब्दात्, अर्थात प्रकृति शब्दात्, क्षम्यतां, प्रकृति शब्देन अत्र प्रकृतिः एव गृह्यते, शसा प्रकृति। तो प्रकृति पुं शब्दात्, अर्थात प्रकृतेः अर्थात पुल्लिंगवाचकात् या पुं शब्दात् अत्र यः शसा सकार तस्य न भवति इति वा प्रश्नः। कीदृशः प्रश्नः अत्र करणीयः? अत्र विकल्पः अत्र दत्ते। कश्चात्र विशेषः भवतु नाम पुंस इत्यस्य कुत्रापि विशेषणत्वं, का हानि? तर्हि प्रथमः विकल्पः गृह्यते चेत् अत्र किमिदं नत्वं पुंसां बहुत्वे, तो पुंसां बहुत्वे नत्वम् इति यदा अयं पक्षः गृह्यते तर्हि का हानि? नत्वं पुंसां बहुत्वे चेत् पुं शब्दात् इष्यते स्त्रियाम्, अर्थात पुंसां बहुत्वे विद्यमानात् तस्मात् शसः सकारस्य नकारः भवति इति चेदुच्यते। यदा स एव पुंस शब्दः यदा स्त्रियां भवति तर्हि किं करणीयं? यथा भ्रूपुंस शब्दः, भ्रूपुंसः शब्दः कस्य बोधकः भवति? यः पुरुषः स्त्रीवेषं धारयित्वा नृत्यति, अभिनयं वा करोति, सः भ्रूपुंसः कथ्यते। वस्तुतः सः पुरुषः, किन्तु स्त्रीयवेषं धारयित्वा तिष्ठति, स्त्रीवेषं धारयित्वा तिष्ठति। अत्र स्तनकेश संबंधात् स्त्री प्रतिभासं भ्रूकुंसार्थम अत्र भ्रूकुंस शब्दम अत्यमन्यते। यतो स्त्रीवेशधारी यः नर्तकः पुरुषः स एव भ्रूकुंसः कथ्यते। अत्र न पुंगतं बहुत्वं। कथं? पुं शब्दात् यत् किंचित गते बहुत्वे तु शस अस्ति, अतः अत्र पुं शब्दात् किंचित गते बहुत्वे तत्र होति, अत्र पुंगतं बहुत्वं नास्ति। तो एवं अत्र भ्रूकुंसान् पश्यति नत्वं न स्यात् इति तस्य स्त्र्यर्थस्य तस्य कथनं भवति, स्त्रीवेशधारी पुरुषस्य कथनं करोति, अतः तत्र नत्वं न स्यात्। यद्यपि नत्वं तत्र इष्यते, नपुंसके तथैव इष्टं तच्च न सिद्ध्यति। यथा अत्र षण्ढ शब्दः षण्ड शब्दः, षण्ढः नपुंसकः, षण्डः नपुंसकः, षण्डकः नपुंसकः,
तो षण् शब्दः षण्डक शब्दः एते नपुंसकस्य वाचकाः भवन्ति, किन्तु एवं भूताः शब्दाः एते पुल्लिङ्गाः वर्तन्ते। तर्हि अत्रापि पुंसि अविद्यमानात् अत्रापशसा सकारस्य पुरुषवर्णदीर्घात् परस्य नकारः न भवितुमर्हेत्। स्त्री शब्दाच्च प्रसज्यते, स्त्री शब्दाच्च प्राप्नोति। कथं? यथा चञ्चाः पश्य, बद्रिका पश्य, खरकुटीः पश्य। अत्र चञ्चाः का कथ्यते? चञ्चा भवति चञ्चः तृणमयो पुमान्। चञ्चा इति शब्दस्य तृणमय पुमान् गृह्यते। तो चञ्चा इव वर्तते इति चञ्चा इत्यस्य विग्रहः भवति। अत्र इवे प्रतिकृतौ इति सूत्रेण कन् प्रत्ययः भवति। लुम् मनुष्ये इति सूत्रेण तत्र कनः लुक् भवति। अनन्तरं युक्तिवत् व्यक्तिवचने इति सूत्रेण पुनः स्त्रीत्वस्य अतिदेशात् तत्र चञ्चाः इत्येव शसि रूपं जायते। एवं बद्रिकाः इत्यस्यापि बद्रिका इव वर्तते इति बद्रिका, खरकुटी इव वर्तते खरकुटी। अत्रापि कन् प्रत्ययः सर्वत्र कनः लोपः भवति। लुति वचने इति व्यक्तिवद्भावात् तत्र सर्वस्त्रीत्वात् अस्य सत्त्वात् अत्र न भवति। यद्यपि एते शब्दाः पुल्लिङ्गं कथयन्ति, किन्तु अत्र आरोपित स्त्रीत्वसत्त्वात् शसा सकारस्य नकारः न भवति, किन्तु अत्रापि स्यात् यदा पुं शब्दे इति उच्यते तदा। अतः अत्र पुंसां बहुत्वे इति नोक्त्वा वयं कथयामः पुं शब्दात्। पुं शब्दात् इति चेत् इष्टं स्थूरापत्येन सिद्ध्यति। अर्थात् पुं शब्दात् इत्युच्यते पुं वाचकात् शब्दात् या पुल्लिङ्गं कथयति तदापि न भवतु। कथमिति? स्थूरा इति शब्दः वर्तते। स्थूरायाः अपत्यं पुमान् स्थूरः इति भवति। नहीं, क्षम्यतां, स्थूरायाः अपत्यानि पुमांसि इत्युच्यते। अत्र गर्गादिभ्यो यञ् इति सूत्रेण यञ् प्रत्यये एकवचने तत्र स्थौर्यः इति रूपं भवति, किन्तु बहुत्ववीक्षायां तत्र यञ् प्रत्ययस्य लोपः भवति। सूत्रं वर्तते यञ् योश्च। बहुत्ववीक्षायां यञ् प्रत्ययस्य अञ् प्रत्ययस्य लोपः लुक् भवति, लुक् इति शब्देन वर्तते। अतः तत्र निमित्तापाय नैमित्तिकस्याप्यपायः इति रीत्या तत्र यञ् प्रत्ययस्य लोपे तत्र यञ् प्रत्यय निमित्तिका या वृद्धिः वर्तते तस्यापि अभावः भवति। तेन अत्र स्थूराः इति भवति जसि प्रत्यये। शशि प्रत्ययेपि तथैव स्यात्। तेन स्थूरान् पश्य इति स्यात्। अत्र स्थूरा शब्दः अत्र पुंश अत्रापि तत्र स्थितस्य स्थूराः पश्य इति स्यात्, स्थूरान् पश्य इति न स्यात्। एवमेव अत्र अग्रेपि तथैव बोध्यं। यतोहि स्थूराः पश्यत्रापि ग्रहादिभिः यदा यंशित् लुक् भवति, लुक् तद्धित् लुक् इति टापः लुक् भवति। ततः स्थूरशब्दस्य स्त्रीलिङ्गत्वात् अत्र नत्वस्य अप्रसङ्गः स्यात्। स्थूरशब्दः पूर्वं तत्र स्त्रीत्वे अपि स्यात्। यद्यपि द्वितीयपक्षे अत्र एवं रूपं न भवति, तथैव अत्र षण्ढान् इति न सिद्ध्यति, भुरुकुंसान् इति न सिद्ध्यति, चञ्चाः इति न सिद्ध्यति। एवं रूपेण अत्र विचारः। एवं अग्रे उच्यते कुण्डिन्या अरर्कायाः। अत्र कुण्डिन्याः अपत्यानि बहुवचने, एवं अरर्कायाः अपत्यानि। अत्रापि कुण्डिनान् पश्य अररकान् पश्य इति न स्यात्। यतोहि अत्र कुण्डिनी इति भवति, अररका इति भवति। लुपि सति तस्य अत्र टापः लुक् भवति। लुक् तद्धित् लुक् इति सूत्रेण वस्तुतः मुख्यशब्दः तत्र कुण्डनी, तत्र कुण्डिनी इति वर्तते। एवं अत्र अरर्का इति वर्तते। तत्र स्त्रीत्वस्यैव स्थितिः वर्तते। अत्र कथं स्यात्? अत्र पुल्लिङ्ग पुं शब्दात् इति कथनेन तदा उच्यते पुंस् प्राधान्यात् प्रसिद्ध्यति। पुंस् प्रधाना एते शब्दाः, अतो नत्वं भविष्यति। पुंस् प्रधानत्वात् तत्र नतः नकारस्य व्यवस्था अत्र जायते। पुंस् प्राधान्ये तएव स्युः ये दोषाः पूर्वचोदिताः। तो कहे पुंस् प्राधान्य माने फिर माने तत्र मंतव्ये तत्र पुनः ये दोषाः भूकुंसान् षण्ढान् पश्य, षण्डकान् पश्य, चञ्चाः पश्य, बद्रिकाः पश्य, खरकुटीः पश्य इत्यत्र
ये प्रयोगाः पूर्वं दत्ता ये च दोषाः अत्र प्रदर्शिताः ते दोषाः पुनः अपि अत्र आगमिष्यन्ति इति प्रश्नः उदेति। तदा उच्यते तस्माद् यस्मिन् पक्षे अल्पीयांशाः दोषाः तम आदाय तम अस्थाय प्रतिविधेयं दोषेषु। अर्थात यस्मिन् पक्षे भवतूनां सह पक्षः पुंसां बहुत्वेति वा स्यात् पुंशब्दात् वा इति पक्षद्वयम् अस्थितं। तत्र यस्मिन् पक्षे अल्पीयांशाः दोषाः स एव पक्षः अत्र ग्रहणीयः, यः द्वितीयः पक्षः स न ग्रहणीयः। एवं रूपेण अत्र यः पक्षः वर्तते तस्य कस्य पक्षस्य अत्र ग्रहणं स्यात् तर्हि तस्मात् छसो न पुंसि इत्यत्र पुंशब्दात् अर्थात् पुंसि विद्यमानात् शब्दात् पुंसि एवं रूपेण अर्थः क्रियते। तेषां दोषाणां परिहारः अपि तत्र भवति। तत्र परिहारविषये सम्यक्तया विवेचितवान् कैयटः। सः कथयति अर्थपक्षं परतः आश्रयिष्यति। अत्र अर्थपक्षं यदा अर्थपक्षम् आश्रियते अर्थे लिङ्गपक्षम् आश्रियते शब्देनाश्रियते तर्हि अर्थपक्षं परतः तत्र आश्रयिष्यति। तदा द्वयोरपि पक्षयोः दोषाभावः पुंशब्दपक्षे अथवा अत्र बहुत्वे पुंसि इति पक्षे वा पुंसां बहुत इति पक्षे बहुशब्द तत्र पुंशब्दात् वा बहुत अत्र एतस्मिन् पक्षे वा उभयोः पक्षयोः दोषः न भवति। कथं तथा पुंवाची शब्दः पुंशब्दः ततो भूकृंसादयः शब्दाः पुमांसम् आचक्षणाः पुंशब्दाः उच्यन्ते इति नानयोः पक्षयोः फलभेदः। एवं षण्डक शब्दाभ्यां वै पुंस्त्वानुगत एव नपुंसकरूपः अर्थः उच्यते। यथा नपुंसकः अभवत् इति नपुंसक शब्देन उच्यते। एवं स्त्री शब्दे न वैयाकरणैः शक्यं लौकिकं लिंगम आस्थितुम् इति भगवता भाष्यकारेण उक्तं। लौकिकं लिंगम नाश्रीयते। अत्र शास्त्रे तत्र शास्त्रीयं लिंगम आश्यते। अर्थ शास्त्रीयं लिंगम किमस्ति तो अत्र सत्वादीनां यत्र तत्र उपचयः वृद्धि तत्र पुंस्त्वं यत्र अपचयः तत्र स्त्रीत्वं यत्र च तत्र साम्यावस्था तत् नपुंसकलिंगम् इति शास्त्रे विचारितं वर्तते। तादृशं शास्त्रीयमेव लिंगम् अत्र आश्रियते तेन न कश्चन दोषः। स्थूरादयः ये शब्दाः तो प्रत्यय लुकि कृते पुंसि वर्तमानाः पुंशब्दाः एव भवन्ति अतः न कश्चन दोषः तत्र इत्येवं समाहितम्। अतएव एतानि तत्र श्लोकवार्तिकानि भवन्ति। न त्वं पुंसां बहुत्वे चेत् पुंसादाद् इष्यते स्त्रियां नपुंसके तथैवेष्टं स्त्रीशब्दाच्च प्रसज्येत पुंशब्दादिति चेष्टितं स्थूरापत्येन सिद्ध्यति। कुण्डिन्या अररकायाः पुंस्प्राधान्यात् प्रसिद्ध्यति पुंसात् प्रधाने तैव स्युर्दोषा पूर्वचोदिता तस्मादर्थे भवेन्न त्वं बद्रिकादिषु युक्तवत् इत्यं विचार्य। अग्रे तावत् सूत्रं वर्तते अमिपूर्वः। अमिपूर्वः इति सूत्रविषये अत्र काशिकाकारः वदति। काशिकाकारः कथयति अकःसवर्णे दीर्घाति सूत्रात् अकः इत्यस्य अनुवृत्तिः अत्रापि भवति। तेन अकः अमि परतः पूर्वपरयोः स्थाने पूर्वरूप एकादेशः भवति इति एतस्य अर्थः निष्पद्यते। वृक्ष अं प्लृक्ष अं अग्नि अं वायु अं इत्यादिषु स्थलेषु अकः वृक्ष शब्दात् अकारात् परस्य अग्निघटकस्य इकारात् परस्य वायुघटक इति उकारात् परस्य यः अम् इति वर्तते उभयोः स्थाने तत्र पूर्वरूपमेकादेशः पूर्व इति सूत्रेण भवति। अत्र पूर्वग्रहणं किमर्थं वर्तते पूर्व एव यथा स्यात् अर्थात् पूर्वसवर्णः अन्तरतमः मा भूत् पूर्वसवर्णः अन्तरतमः न भवेत्। अतएव उच्यते अन्यथा किं स्यात् कुमारी अम् इत्यत्र कुमारी घटकः ईकारः द्विमात्रिकः अम् घटकः अकारः एकमात्रिकः तर्हि उभयोः स्थाने सादृश्यात् त्रैमात्रिका स्यात् चेत् अत्र पूर्वसवर्ण दीर्घः इति कथनं न स्यात्। एवम् अत्र विचारः वर्तते। वाच्छन्दसित्यस्य अत्रापि सम्बन्धः भवति। तेन शमीं च शम्यं च गौरीं च गौर्यं च
इत्येवं रूपेण एतस्य समाधानम् अत्र प्रस्तुतम्। अत्र उच्यते भाष्यकारेणापि अत्र वाच्छन्दसित्य सम्बन्धः अत्रापि भवति। तेन यमीं च यम्यं च शमीं च शम्यं च गौरी च गौर्यं च किशोरीं च किशोर्यं च अर्थात् छन्दसि विषये वैकल्पिकी प्रवृत्तिः पूर्वा इत्यस्य भवति। तेन यदा पूर्वरूपं तदा अमीं यमीम् इति भवति, यदा न पूर्वं तदा यणि सति यम्यं च इति भवति। एवं शमी अम् इत्यवस्थायां यदा तत्र पूर्वरूपं तदा शमीम् इति भवति, यदा न पूर्वरूपं तदा यणि सति शम्यम् इति भवति। एवं गौरी अम् इत्यत्रापि यदा पूर्वरूपं तदा गौरीम् इति, यदा न पूर्वरूपं तदा यणि सति गौर्यञ्च इति भवति। एवं किशोरी अम् इत्यत्रापि यदा पूर्वरूपं तदा किशोरीम् इति भवति, यदा न पूर्वरूपं तदा यणि सति किशोर्यम् इति रूपं जायते। तो एवं विचारः अत्र भाष्येऽपि पूर्वः इति सूत्रे विहितः वर्तते। अग्रे तावत् सूत्रं वर्तते सम्प्रसारणाच्च। सम्प्रसारणाच्च इति सूत्रविषये अत्र काशिकाकारः कथयति, अत्र अमि पूर्वः इत्यस्मात् सूत्रात् पूर्वः इत्यस्य अनुवृत्तिर्भवति। तेन सम्प्रसारणात् अचि परे पूर्वपरयोः स्थाने पूर्वरूपमेकादेशः भवति इति एतस्य अर्थः अत्र सम्पद्यते। अत्र एतस्मिन् सूत्रे सम्प्रसारणाच्च इत्यत्र अचि इति कथनं वर्तते। अचि इत्यस्य लाभः कस्मात् वर्तते एतद्विषये चिन्तनीयं। कस्मात् अचि इत्यस्य अनुवृत्तिः एतस्मिन् सूत्रे वर्तते। तत्र एवमस्ति, इतः पूर्वं यत् सूत्रं वर्तते इको यणचि इति। इको यणचि इत्यस्मात् सूत्रादेव अत्रापि अचि इति पदस्य अनुवर्तनं वर्तते। अचि किम्? अचि इत्यस्य यत्र यत्र अचि इत्यस्य आवश्यकता वर्तते एतस्मिन् तत्र पादे इको यणचि इत्यस्मात् सूत्रात् अनन्तरं यानि सूत्राणि सन्ति तेषु सर्वेषु क्षेत्रेषु अचि इत्यस्य अनुवृत्तिः इको यणचि इत्यस्मादेव सूत्रात् जायते इति बोध्यं। तत्रापि तस्मादेव अचि इत्यस्य अनुवृत्तिर्भवति इति ज्ञातव्यं वर्तते। अतः सम्प्रसारणात् अचि परे पूर्वपरयोः पूर्वरूपमेकादेशः भवति इति अर्थः एतत् सम्बध्यते। अत्र यानि उदाहरणानि तत्र दत्तानि सन्ति तेन इष्टम् उक्तं गृहीतम् एवं वर्तन्ते। अत्र यज् धातोः वप धातोः ग्रह धातोः ता प्रत्ययः भवति। यजता वपता ग्रहता इति भवति। यजता वपता इत्यत्र वचिष्वपि यजादीनां किति इत्यस्मात् तत्सम्प्रसारणे कृते इ अज उ अप इति स्थिति भवति। सूत्रम् अत्र प्रवर्तते सम्प्रसारणाच्च इति। अत्र सम्प्रसारणं भवति इ इति उ इति, अच् परे भवति अ इति। तत्र पूर्वपरयोः अत्र पूर्वरूपे सति इज इति भवति उप इति भवति। इज घटकायः जकारः तस्य स्थाने ब्रश्य ब्रज सृज विजय यजराज भ्राच शांशः इति सूत्रेण मूर्धन्यषकारे कृते ता तकारस्य ष्टुत्वे इष्टम् इति भवति। उक्तम् इत्यत्रापि वर्णसम्मेलने उक्तम् इति जायते। ग्रह इत्यत्र गृह्य इति सूत्रेण सम्प्रसारणे कृते सति ग्र रि अ इति भवति। यतो हि रि इति सम्प्रसारणं भवति। तो ग्र ग रि आ इति भवति। अत्र सम्प्रसारणं भवति रि इति, अच् परे भवति अ इति। उभयोत्र पूर्वस्थाने अत्र पूर्वपरयोः अत्र पूर्वरूपे सति गृह इति भवति। तो गृहता इति भवति। अत्र इडागमे तस्य दीर्घे च कृते गृहीतम् इति जायते। सम्प्रसारण विधान सामर्थ्यात् विगृहीतस्य श्रवणे प्राप्ते पूर्वत्वं विधीयते। विगृहीतश्रवणे प्राप्ते, यदा अत्र विग्रहावस्थायां तेषां तथा श्रवणं भवति तदैव भवति, अन्यथा न भवति।
यथा यज् इत्यत्र इ अच इति विगृहीतस्वरूपं वर्तते, वप् इत्यत्र सम्प्रसारणे सति उ अप इति भवति, तदा भवति, अन्यथा न भवितुमर्हति। अत्रापि वाच्छन्दस् इत्यस्य सम्बन्धः जायते, तेन वैकल्पिकी प्रवृत्तिः पूर्वरूपस्य अत्रापि भवति। तेन मित्रो नो अत्र वरुणो यज्यमानः इत्यपि रूपं जायते, इज्यमानः इति रूपं भवति। यदा पूर्वरूपं भवति तदा इज्यमानः, यदा न भवति तदा यज्यमानः। तो एवं अत्र विचारः प्रवर्तते। अत्र परपूर्वत्व विधाने सति अर्थवत् संप्रसारण विधानम् इति इष्टः इत्येवम् आदिषु पूर्वत्वाभावे यणादेशः भवत्येव तात्पर्यम्। अंतरंगे च अचि कृतार्थं वचनमिति बाह्ये पश्चात्सन्निपाते पूर्वत्वं न भवति। तात्पर्यं किमस्ति? अर्थात एकस्मिन् तत्र शब्दे एव संप्रसारणम् अपि भवति, संप्रसारणात् उत्तरम् अच अपि स्यात्। एकस्मिन् भिन्ने पदे सति न भवति। कथं? यथा शकं ह्वयते इति विग्रहे अत्र शकपूर्वकात् ह्वे तत्र ह्व धातु, ह्व इति धातुः वर्तते। तो ह्व इत्यस्मात् यदा अत्र किप् प्रत्ययः भवति तदा ह्व इत्यत्र वकारस्य अत्र संप्रसारणे सति शक उ इति भवति, शक ह उ इति भवति। अत्र उ इत्यस्मात् परे किमपि नास्ति इति कृत्वा अत्र शकहु इत्यत्र अचि परे भावात् तत्र पूर्वरूपं भवति। यद्यपि शक हु औ इति जायते तर्हि औ इति परे वर्तते, किन्तु औ इति भिन्नपदकत्वं वर्तते। अर्थात् तत् शब्दस्यैव अवयवः नास्ति, औ इति विभक्तिः भवति। यत्र समासः शकहु अर्थमिति शकह्वर्थम्, अत्र अर्थ इति अपरं पदमेव भवति, पदघटकमेव आकारः वर्तते। अतः एतस्य प्रवृत्तिः तत्र जायते। एवं रीत्या शोभनः विचारः एतस्य सूत्रस्य अत्र समागतः वर्तते। पश्यामस्तावत् वयं भाष्ये कीदृशः विचारः तस्मिन् सूत्रे वर्तते। अधुना भाष्यकारः कथयति अत्रापि वाच्छन्दसि इत्यस्य सम्बन्धः इत्यस्मिन् सूत्रेपि भवति। तेन मित्रावरणो यज्यमानः मित्रावरणो इज्यमानः इति रूपद्वयं जायते। अर्थात् अत्र यज धातुः वर्तते, यजदेव पूजा संगीतकरण यज्ञदानेषु इत्यर्थे वर्तते। अत्र इज्यते इति यज्यमानः, यज धातोः अत्र कर्मणि प्रत्ययः, तदा इज्यते इति भवति। तत्रैव शानच् प्रत्ययः भवति। अत्र लटः शत्रुशानच प्रथमा समानाधिकरण इति सूत्रेण यदा अत्र शानच् प्रत्ययः भवति तत्र यज शानच् इति भवति। शानच् यत्र आन् इत्यवशिष्टे शकारस्यापि आनच् इत्यत्र चकारस्य न घटकस्य अकार तत्र चकारस्य संज्ञा भवति, आन इति अवशिष्यते। अत्र यज आन इति भवति, यतोहि अत्र यक् प्रत्ययः भवति। यतोहि शानचि षित् वर्तते तस्य सर्वधातुक संज्ञा भवति, सार्वधातुके इति यक् भवति। तो या तत्र यज्य आन इति जायते। आने मुख्य सूत्रेण मुगागमे सति यज्यमान इति भवति। यकारस्य अत्र यदा संप्रसारणं भवति वचिष्वपि यजानां किति च इत्यनेन तदा इज्यमानः इति भवति, पक्षे यज्यमानः इति भवति इति रूपद्वयम् अत्र जायते। तो एवं रूपद्वयं छन्दसि लोके तावत् केवलं इज्यमानः इति प्रयोगः भवति। अत्र वार्तिकग्रन्थः वर्तते संप्रसारणात् परपूर्वत्वे समानांग ग्रहणम् असमानांग प्रतिषेधार्थम। संप्रसारणात् परपूर्वत्वे, परपूर्वतात् पूर्वरूपे पररूपे च कृते समानांग ग्रहणं करणीयं। समानांगम इत्यस्य किं तात्पर्यम्? यदि संप्रसारणं तस्मात् परः अच एकस्मिन् अंगे अर्थात एकस्मिन् एव शब्दे अंगसंज्ञा का प्रत्यय परे प्रकृते अंगसंज्ञा भवति।
उस तत्र अंगस एकस्यैव अंगस्य स्यात् इत्येव अंगशब्दस्य प्रयोगः एकस्मिन् शब्दे इति न कथितं वर्तते। चेद् अंगः वर्तते शब्दोऽयमादाय तर्हि सोऽपि अंगं भवितुमर्हति। अतः एकस्मिन् अङ्गे भवतः तदा पूर्वरूपैकदेशः भवति, अन्यथा न भवति। यथा अत्र शक्वर्थम् अस्मिन् अंगे संप्रसारणम् अन्यस्मिन् अच् अत्र अतः तत्र पूर्वैकदेशः भावः अत्र वर्तते। अन्तवद्भावेन उकारस्य संप्रसारणत्वम् अन्तवद्भावेन उकारस्य संप्रसारणत्वं जायते, अर्थात् संप्रसारणत्वं तस्य भवति। एवं तावत् यतोहि अत्र किं भवति शकहु इति, यतोहि शकं ह्वयते अत्र ह्वे धातु ह्वे आह्वाने अत्र शकहु ए अत्र हु इत्यस्य संप्रसारणे ह्वा इत्यत्र से उ इति भवति। ए इत्यस्य संप्रसारणे से पूर्वरूपे सति शकहु इति भवति। अतः अन्तादिवच सूत्रेण अन्तवद्भावात् उ इत्यत्र संप्रसारणत्व धर्मः आयति, अतः उ इति संप्रसारणं भवति। तस्मात् संप्रसारणात् अच्परे पूर्वरूपमेकदेशात्र न भवति इति कथनस्य आशयः। एवं अत्र शकह्वर्थं परिव्यर्थम् इत्यत्र व्येय धातुः वर्तते। व्येय धातुः इत्यस्य उदाहरणं वर्तते। अत्रापि संप्रसारणादि कार्ये सति वि इति भवति। तस्यैव परिवि अर्थम् इति परिव्यर्थम् इति वर्तते। एतस्य उत्तरं वदति भाष्यकारः सिद्धम् असंप्रसारणात्। एतत् सिद्धं कथं सिद्धम् असंप्रसारणात्। इदं संप्रसारणमेव नास्ति। कथम् असंप्रसारणम् उच्यते वाक्यस्य संप्रसारणसंज्ञानवर्णस्य, अर्थात् वाक्यस्य तद् घटितसमुदायस्य संप्रसारणसंज्ञा भवति, वर्णस्य न भवति। अथ वर्णस्य संप्रसारणसंज्ञायां दोष एव। अथ वर्णस्य संप्रसारण वर्णश्चेत् स्यात् तस्यां संप्रसारणसंज्ञायां दोषः स्यात्। वर्णश्च तदा उच्यते वर्णस्य संप्रसारणसंज्ञायां न दोषः। कथम् अन्योयम संप्रसारण स्थाने एकः आदिश्यते, अर्थात अयम संप्रसारण विशेषः अन्यः। कथम संप्रसारण स्थाने तत्र एकः आदिश्यते। अत्र संप्रसारणं भवति उ इति, असंप्रसारणं भवति ए अति इति। अनेन स्थाने किं भवति पूर्वरूपं भवति अत्र उ इति। तर्हि संप्रसारण स्थाने यद् वर्तते तस्यापि संप्रसारण संज्ञा भवति, किन्तु तस्मात् संप्रसारणात् तद् भिन्नं वर्तते। वाक्य संप्रसारण संज्ञायां वर्णस्य अत्र संप्रसारण संज्ञा न भवति, अत्र उ इति संप्रसारणं न स्यात्। यदा संप्रसारणमेव न स्यात् तर्हि अत्र तस्मिन् परे पूर्वरूपमेकदेशः न भवितुमर्हति शकह्वर्थम् इत्यादिषु स्थलेषु। स तु संप्रसारण निवर्तितत्वात् संप्रसारण व्यपदेशम् औपचारिकं लभते, वास्तविकं संप्रसारणं तत्र न वर्तते। अतएव अत्र शकह्वर्थम् इत्यादि तु एकदेशास्त्रेण निर्वर्तितः उकारः इति नास्ति। संप्रसारण व्यपदेशः अर्थात् संप्रसारण तत्र व्यवहारः न भवति इत्यर्थः। तो एवम् अत्र समाहितम्। अग्रे तावत् उच्यते कार्यकृतत्वाद् वा अथवा सकृत्कृतं पूर्ववत्वम् इति कृत्वा पुनः न भविष्यति। यतो शक हु ए इत्यवस्थायाम् अत्र पूर्वं संप्रसारण इति सूत्रस्य प्रवृत्तिः जाता, तेन संप्रसारणं जातं, पूर्वरूपमपि जातं, तेन शकहु इति भवति। अनन्तरम् अन्तवद्भावेन तत्र सांप्रसारणत्वम् आदाय पुनः अचिपरे संप्रसारणात् चेत् सूत्रस्य प्राप्तिर्न भविष्यति इति तात्पर्यम्। अतः सकृत्कृतं पूर्वत्वम् इति कृत्वा पुनः न भविष्यति इत्यस्य तात्पर्यं वर्तते। कथम् लक्ष्ये लक्षणं सकृदेव प्रवर्तते। लक्ष्ये लक्षणस्य एकदैव प्रवृत्तिर्भवति, वारं प्रवृत्तिर्न भवति। अत्र शास्त्रेऽपि श्रूयते वसन्ते ब्राह्मणः अग्निन् आदधीत इत्येवम् उक्तं शास्त्रे। तदा एकवारमेव अग्न्याध्यानं कृतं भवति, सकृत् आधाय कृतः शास्त्रार्थः इति कृत्वा पुनः प्रवृत्तिर्न भवति। अर्थात् कृतः शास्त्रार्थः अर्थात् शास्त्रस्य पालनं कृतं, शास्त्रस्य प्रयोजनं दत्तं, निर्वृत्तं सिद्धं, पुनः शास्त्रस्य प्रवृत्तिर्न भवति। अग्न्याधानाय तस्य प्रवृत्तिर्न क्रियते, शास्त्रे तस्य निर्णयतत्वात्, तस्य आचार्य स्थापितत्वात्। उच्यते
भवतः कथनं यद्यपि उचितं वर्तते किन्तु एतस्य उपस्थानं शोभनं नास्ति, विषमः उपन्यासः, युक्तं यत् तस्यैव पुनः प्रवृत्तिर्न भवति। एतत् कथं तत्र शोभनमेव एकदा प्रवृत्तस्य शास्त्रस्य पुनः तस्मिन् एव लक्ष्ये प्रवृत्तिर्न भवति। तत्र सकृत लक्ष्ये लक्षणं सकृदेव प्रवर्तते इति नियमः वर्तते। यत्तु तदाश्रयं प्राप्नोति न तच्छक्यं वा, किन्तु यत् तदाश्रयं कार्यं तस्य कार्यस्य बाधा न भवति। यदा वसन्ते ब्राह्मणः अग्निष्टोमादिभिः क्रतुभिर्यजेत, तो ब्राह्मणः अग्निष्टोमादिभिः क्रतुभिः वसन्ते यजेत, तो अग्न्याधान निमित्तं वसन्ते वसन्ते इज्यते। अग्न्याधान निमित्तं प्रत्येकं वसन्ते इज्यते। एकस्मिन् वसन्ते कार्यं कृतम् अन्यस्मिन् वसन्ते न भवेत्, तो एवं नास्ति। प्रत्येकं वसन्ते तत्तत् कार्यम् उच्यते। अग्न्याधान निमित्तं वसन्ते वसन्ते इज्यते, तो प्रत्येकं वसन्ते तत्र एकस्मिन् वसन्ते कार्यं कृत्वा इति अन्यस्मिन् वसन्ते तत् कार्यं न त्यज्यते इत्यर्थः। तस्मिन् वसन्ते भी तत् कार्यं क्रियते एव। एवं तस्मात् पूर्व उक्त एव परिहारः सिद्धम असंप्रसारणात्, तत्र अत्रापि परिहारः उक्तः भवति, अर्थात् असंप्रसारणात् तत्सिद्धम एतस्य आशयं वदति कैयटः। सः कथयति परांगम अग्न्याधानम यज्ञ मुख प्रत्यर्थम इति पुनः क्रियमाणं फलाभेदात् तदेव उच्यते। अर्थात् परांगम अग्न्याधानम यज्ञ मुख प्रतिप्रत्य यज्ञ मुख्यस्य सिद्धये पुनः क्रियमाणं तत्र फलभेदाभावात् भेदाभावात् तदेव उच्यते, तदेव पुनः उच्यते इत्यर्थः। पुनः क्रियते तत्प्रयोजनाभावात् न अनुष्ठीयते, किन्तु प्रयोजनः तस्य अनुष्ठानं न भवति इति तात्पर्यं तस्य प्रदीपकारः कथयति। यत्तु तदाश्रयमिति एतस्य कथनमत्र करोति। यत्तु तदाश्रयं प्राप्नोति न शक्यं बाधितुं। किं तात्पर्यं तस्य? यस्मात् फलावाप्तिः तत्फलभेदात् भिद्यमानम् असकृत अनुष्ठीयते। यस्मात् फलावाप्तिः, यस्मात् फलस्य संप्राप्तिः भवति, तत्फलभेदात् तस्य फलभेदात् भिद्यमानं फलभेदात् तस्य भेदः भवति। एकं फलं तस्य एकस्य कार्यस्य फलम्, अपरं द्वितीयस्य कार्यस्य फलम्, अपरं तृतीयस्य कालस्य फलम्, एवं रूपेण तत्र फलभेदात् भिद्यमानम् असकृत अनुष्ठानमपि भिद्यते इत्यर्थः। अग्न्याधान निमित्तम् अर्थात अग्न्याधान निमित्तं हेतु अस्य इति अग्न्याधान निमित्तम् अर्थात क्रिया विशेषण निमित्तं भवति। एवं यहापि शास्त्रपूर्वके ज्ञाने प्रयोगे वा फलम् इति फलान्तरार्थी शब्दान्तरे लक्षणम् आवर्तयेत् इति तस्य अपरिहारः कार्यकृतत्वात्। तो इत्थम् एतस्य विषयेपि अत्र विचारः प्रवर्तितः। अत्र अग्रेपि तत्र उक्तं वर्तते यदि तर्हि नेदं सम्प्रसारणं हूत इति दीर्घत्वं न प्राप्नोति। उब्धायाः इति सूत्रेण दीर्घत्वं भवति, सम्प्रसारणं नास्ति, तर्हि हूत इत्यत्र उब्धायास्य इति सूत्रेण कथं भवितुमर्हति? न स्यात्। तदा उच्यते दीर्घत्वं वचनप्रामाण्यात्। अनवकाशं दीर्घत्वं वचनप्रामाण्यात् तत्र भवति, तेन हलः इत्यत्र दीर्घः प्रवर्तते। इत्थम् अतीव शोभनतया एतस्य प्रतिपादनं वर्तते। अग्रेपि एतस्य सूत्रस्य प्रतिपादनम् अवशिष्यते, किन्तु समयाभावात् अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।